अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे पञ्चमः सर्गः। ततः समध्यं गन्तमं सुमन्तं ज्योत्स्नावितानं महदध्वमन्तं ददर्श धीमान् दिवि भानुमन्तं गोष्ठे वृषं मत्तमिव भ्रमन्तं लोकस्य पापानि विनाशयन्तं महोदधिं चापि समेदयन्तं भूतानि सर्वाणि विराजयन्तं ददर्श सीतां सुमाताभियान्तं या भाति लक्ष्मीर्भविमन्दरस्ता तदा प्रदोषेषु च सागरस्ता तदैव तोयेषु च पुष्करस्ता रराजसा चारुनिशाकरस्ता हंसो यदा राजत पञ्जरस्तः सिंहो यथा मन्दरकन्दरस्ता वीरो यदा गर्वितकुञ्जरस्ता चन्द्रो विबभ्राज तदम्बरस्तः स्थितः ककुद्मानीव तीक्ष्णशृङ्गो महाचलश्वेत इव च शृङ्गः हस्तीव जम्बूनदबद्धशृङ्गो रराजचन्द्रपरिपूर्णशृङ्गः विनिष्टसीताम्बुतशापारपङ्को महाग्रहग्राहविनिष्टपङ्कः प्रकाशलक्ष्णाश्रयनिर्मलाङ्को रराजचन्द्रो भगवान् शशाङ्कः शिलातलं प्राप्य यदा मुगीन्द्रो महारणं प्राप्य यदा गजेन्द्रः राज्यं समासाद्य यदा नरेन्द्रस्तदा प्रकाशो विरराजचन्द्रः प्रकाशचन्द्रोदय नष्टदोष प्रवुद्धरक्ष पिशिताशदोषः रामाभिरामेरीतचित्तदोष स्वर्गप्रकाशो भगवान् प्रदोषः तन्त्री स्वनाकर्णसुका प्रवृत्ता स्वपन्ती नार्यपतिभिः सुवृत्ताः नक्तं चरच्चापि तदा प्रवृत्ता विहत्तुमच्युद्भतरुद्रवृत्ताः मत्तप्रमत्तानि समाकुलानि रता स्वभद्रसनसङ्कुलानि वीरश्रिया चापि समाकुलानि ददर्श धीमान् स कपिकुलानि परस्परं चादिकामाक्षिपन्ति भुजाञ्च पीनानधिनिक्षिपन्ति मत्तप्रलापनधिकं क्षिपन्ति मत्तानि चान्योन्यमधिक्षिपन्ति रक्षांसि वक्षांसि च विक्षिपन्ति गात्राणि कान्तासु च विक्षिपन्ति रूपाणि चित्राणि च विक्षिपन्ति दृढानि चापानि च विक्षिपन्ति ददर्श कान्ता च समालभ्यन्त्यः तदा परस्तत्र पुनः स्वन्यः सुरूपवक्त्रा च तदा हसन्यः क्रुद्धा परच्चापि विनश्वसन्यः महागजैश्चापि तदा नदद्भिः सुपूजितैश्चापि तदा सुसुद्भिः रराजवीरैश्च विनश्वसद्भिः ह्रदो भुजङ्गैरीव निशश्वसद्भिः बुद्धिप्रधानान् रुचिराभिधानान् संश्रद्धधनानान् जगताप्रधानान् नानाविधानान् रुचिराभिधानान् ददर्श तस्यां पुर्यातु दानान् ननन्द दृष्ट्वा स च तान् स्वरूपान् नानागुणानात्मगुणानुरूपान् विद्योतमानः सदानुरूपान् ददर्श काञ्चिच्च पुनर्विरूपान् ततो वरार्हः सुविशुद्धभावा तेषां स्त्रियस्तत्र महानुभावाः प्रियेषु पानेषु च सक्तभावा ददर्श तारा इव सुप्रभावाः श्रया ज्वलन्तिस्त्रपयोगगूढा निशीथकाले रमणोपगूढाः ददर्श काचित् प्रमदोपगूढा यदा विहङ्गा कुसुमोपगूढाः अन्या पुनर्हन्यत्तलोपविष्टा तत्र प्रियाङ्केषु सकपो विविष्टा भर्तुप्रिया धर्मपरा निविष्टा ददर्श धीमान् मदनाभिविष्टाः अप्रावृता काञ्चन राजिवर्णा काचित् पराच्च वर्णाः पुनश्च काचिच्च सलक्ष्मवर्णा
कान्ताप्रहीनरुचिराङ्गवर्णाः ततः प्रियान् प्राप्य मनोभिरामान् सुप्रीतयुक्ता प्रसमीक्ष रामाः गृहेषु वृष्टा परमाभिरामा हरिप्रवीरस्य ददर्श रामाः चन्द्रप्रकाशच्च हि वक्त्रमाला वक्राक्षिपक्ष्माच्च सुनेत्रमालाः विभूषणानां च ददर्शमाला शतहृदानामिव चारुमालाः न त्वेव सीतां परमाभिजातां पतिस्थिते राजकूले प्रजातां लतां प्रफुल्लामिव साधुजातां ददर्श तन्वीं मनसाभिजाताम् सनातने वत्मनि सन्निविष्टां रामे क्षणातां मदनाभिविष्टां भर्तुर्मनश्रीमदनप्रविष्टां स्त्रीभ्यो वराभ्यश्च सदा विशिष्टां उष्णार्धितां सानुसृतास्रकण्ठीं पुरावरार्होत्तमनिष्कमकण्ठीं सुजातपक्ष्माभिरक्तकण्ठीं वने प्रनुत्तामिव नीलकण्ठीं अव्यक्तरेखामिव चन्द्रलेखां पांसु प्रदिग्धामिव हेमरेखां शतप्ररूढामिव बाणरेखां वायुप्रभिन्नामिव मेघरेखां सीतामपस्मनुजेश्वरस्य रामस्य पत्नीं वदतां वरस्य बभूव दुःखाभिहतश्चिरस्य प्लवङ्गमो मन्द इवाचिरस्य इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे पञ्चम सर्गः। अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे षष्ठ सर्गः। सनिकामं विमानेषु विषण्णकामरूपधृत् विचचार पुनर्लङ्कां लाघवेन समन्वितः आससाधात लक्ष्मीवान् राक्षसेन्द्रनिवेशनम् प्राकारेणार्कवर्णेन भास्वरेणाभिसंवृतम् रक्षितं राक्षसैर्घोरैः सिंहैरिव महाध्वनम् समीक्षमाणो भवनं चकासे कपिकुञ्जरः रूप्यकोपहितचित्रैस्तोरणैर्हेमभूषितैः विचित्राभिश्च कक्षाभिर्द्वारैश्च रुचिरैर्वृतम् गजास्थितैर्महामन्त्रैः शूरैश्च विगतश्रमैः उपस्थितमसंहार्यै हयैः स्यन्धनयायिभिः सिंहव्याघ्रातनुत्राणैर्धान्तकाञ्चनराजतैः घोषवद्भिर्विचित्रैश्च सदा विचरितं रथैः बहुरत्नसमाकीर्णं पर्याच्चसनभाजनं महारथसमावासं महारथमहास्वनं दृश्चैश्च परमोदारैस्तैस्तैश्च मृगपक्षिभिः विविधैर्बहुसहस्रैः परिपूर्णं समन्ततः विनीतैरन्तपालैश्च रक्षोभिश्च सुरक्षितं मुख्याभिश्च वरस्त्रीभिः परिपूर्णं समन्ततः मुदितप्रमादारत्नं राक्षसेन्द्रनिवेशनं वराभरणसंहाद्रै समुद्रस्वनविस्वनम् तद्राजगुणसम्पन्नं मुख्यैश्चागरुचन्दनैः महाजनैः समाकीर्णं सिंहैरिव महध्वनं भेरीमृदङ्गाविरुतं शङ्खघोषनिनादितं नित्यार्चितं पर्वहुतं पूजितं राक्षसैः सदा समुद्रमिव गम्भीरं समुद्रमिव निस्वनं महात्मनो महाद्वेष्मा महारत्नपरिच्छदं महारत्नसमाकीर्णं ददर्श स महाकपिः विराजमानं वपुषा गजास्वरथसङ्कुलं लङ्काभरणमित्येव सोमन्यत महाकपिः चचार हनूमांस्तत्र रावणस्य समीपतः
गृहद्गृहं राक्षसानं उद्यानानि च वानरः वीक्षमाणो हस्यन्त्रस्तत्प्रसादाञ्च चचारसः अवप्लुत्य महावेगप्रहस्तस्य निवेशनं ततोऽन्यत् पुप्लवे वेश्मा महापार्श्वसस्य वीर्यवान् अधमेघप्रतीकाशं कुम्भकर्णनिवेशनं विभीषणस्य च तथा पुप्लवे स महाकपिः महोदरस्य च गृहं विरूपाक्षस्य चैव हि विद्युज्जिह्वस्य भवनं विद्युन्मालेस्तथैव च वज्रदंष्ट्रस्य च तथा पुप्लवे स महाकपिः सुकस्य च महातेजास् सारणस्य धीमतः तदा चन्द्रिजितो वेश्मा जगाम हर्यूथपः जम्बुमाले सुमालेश्च जगाम हरिसत्तमः रश्मिकेतोश्च भवनं सूर्यशत्रोस्तथैव च वज्रकायस्य च तथा पुप्लवे स महाकपिः धूम्राक्षस्य च सम्पूते भवनं मारुतात्मजः विद्युद्रूपस्य भीमस्य गणस्य विगणस्य च सुकनासस्य वक्रस्य शटस्य विकटस्य च ब्रह्मकर्णस्य दंष्ट्रस्य रोमसस्य च राक्षसः युद्धोन्मत्तस्य मत्तस्य ध्वजग्रीवस्य नादिनः विद्युज्जिह्वेन्द्रजिह्वानां तथा हस्तिमुखस्य च करालस्य पिशाचस्य शोणिताक्षस्य चैव हि क्रममाणाक्रमेणैव हनुमान् मारुतात्मजः तेषु तेषु महर्षेषु भवनेषु महायसाः तेषां वृद्धिमतां वृद्धिं ददर्श स महाकपिः सर्वेषां समितिक्रम्य भवनानि समन्ततः आससाधात लक्ष्मीवान् राक्षसेन्द्रनिवेशनं रावणस्य पासायन्यः ददर्श हरिसत्तमः विचरन् हरिशार्दूलो राक्षसीर्विकृतेक्षणाः शूलमुद्गरहस्ताच्च शक्तितोमरधारिणीः ददर्श विविधान् गुल्मान् तस्य राक्षत्पतेर्गृहे राक्षसां च महाकायन् नानाप्रहरणोद्यतान् रक्तान् श्वेतान् सिताञ्चैव हरिं चापि महाजवान् कूलिनान् रूपसम्पन्नान् गजान् परगजारुजान् निष्ठितान् गजशिक्षायाम् ऐरावतसमान्युधि निहन्रुन् परसैन्यानां गृहे तस्मिन् ददर्श सः क्षरतच्च यथा मेघान् स्रवतच्च यथा गिरीन् मेघस्तनितरिनिर्घोषान् दुदर्शान् समरे परैः सहस्रं वहन्तिस्तत्र जाम्बूनदपरिष्कृताः हेमजाला परिचिन्नास्तरुणादित्य सन्निवाः ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने शिबिका विविधाकार स कपिर्मारुतात्मजः लता गृहाणि चित्राणि चित्रशाला गृहाणि च क्रीडागृहाणि चान्यानि धारुपर्वतकानपि कामस्य गृहकं रम्यं दिवा गृहकमेव च ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने समन्धरगिरिप्रख्यं मयूरस्थानसङ्कुलं ध्वजयष्टिभिराकीर्णं ददर्श भवनोत्तमम् अनेकरत्नसङ्कीर्णं निधिजालं समन्ततः धीरनिष्ठितकर्मान्तं गृहं भूतपतेरिव अर्चिर्भिश्चापि रत्नानां तेजसा रावणस्य च विरराजात दत्वेष्मा रश्मिमानिव रश्मिभिः जाम्बूनदमायान्येव शयान्यानसनानि च भाजनानि च मुख्यानि ददर्श हरियूथपः मत्वा सवकृतक्लेदां मणिभाजनसङ्कुलं मनोरममसम्बन्धां कुबेरभवनं यथा नुपुराणां च मेघोषेण
काञ्चीनां निनदेन च मृदं कतुलघोषैश्च घोषवद्भिर्विनादितं प्रसादसङ्घातयुतं स्त्रीरत्नशतसङ्कुलं सुव्यूढकक्षं हनुमान् प्रविवेश महागृहम् इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे षष्ठः सर्गः। ओम नमः शिवाय।